हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानहम् अश्वपूर्वामृतमध्यामस्य नादप्रबोधिनीं श्रीं देवीमुपह्वये श्रीर्मा देवीर्षुषदाम् कांसोऽस्मिनां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थिरां पद्मवर्णां तामिहोपह्वये श्रियम् चन्द्रां प्रभासां यददा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां मृणे आदित्यवर्णे तपसो जातो वनस्पतिस्तववृक्षोऽधुविद्वः तस्य फलानि तपसां ददन्तु मायान्तरायाश्च बाह्या लक्ष्मीः उपैकमान् देवसखः कीर्तिश्च मणिना सह प्रातर्भूतो सराष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु चक्षुभासामलान् ज्येष्ठां लक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्णुत मे गृहात् गन्धद्वारान्धराजशान्नित्यपुष्टाङ्गरीषणीम् ईश्वरीं सर्वभूतानां ताम्योपह्वये श्रियम् मनसः काममापूतिं वाचः सत्यमशीमहे पशूनागरूपमन्नस्य वैश्वेशयतान्यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपत्सृजन्तु स्निग्धानि चिक्लीतव समे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्राण्यकर्णीं यक्षिं स्वर्णां मे मालिनीम् सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्मालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं प्रभूतङ्गावो दास्योऽश्वान् विन्देयं पुरुषानहम् यशस्यवेदो भूत्वा जुहुयादाज्यमन्महम् सूक्तं पञ्चदश श्रीरामस्य रञ्जवेद महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्।